श्री श्रीमात्रेय नम श्री महावाहीोत्तरशतनावलि ओम वराहवदनाय नम ओम वाराह्य नम नमः ओम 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 नम नमः चक्रिण्य नम गदा हस्ताये नम ओम मुसलधारिण्य नम ॐ हलसकादिसमायुक्ताय नमः ॐ भक्तानाम् अभयप्रदायै नमः ॐ इष्टार्धदायिन्यै नमः ॐ घोराय नमः ॐ महाघोराय नमः ॐ महामायाय नमः ॐ वार्ताल्यै नमः ॐ जगदीश्वर्यै नमः ॐ अन्धे अन्धिन्यै नमः ॐ रुन्धे रुन्धिन्यै नमः ॐ जम्भे जम्भिन्यै नमः ॐ मोहे मोहिन्यै नमः ओम स्तंभे स्तंभ नम ओं देंेश्य नम ओं शत्रुनाशि नम ओष्टभुजाई नम ओतुस्ताय नम ओं उन्मत्भरवाकस्थ नम ओं कपिलोचनाय नम ओं पंचम्य नम ओं लोकेम ओं नमः ओम ओं अंजनाद्रिप्रतीका नमः ओम सिंहारूढ़ा नमः ॐ त्रिलोचनाय नमः ॐ श्यामलायै नमः ॐ परमाय नमः ॐ ईशान्यै नमः ॐ नीलाय नमः ॐ इन्दीवरसन्निभाय नमः ॐ घनस्तनसमोपेताय नमः ॐ कपिलाय नमः ॐ कलात्मिकायै नमः ॐ अम्बिकायै नमः ॐ जगद्धारिण्यै नमः ॐ भक्तोपद्रवनाशिन्यै नमः ॐ सुगुणाय नमः ॐ निष्कलाय नमः ॐ विद्याय नमः ॐ नित्याय नमः ॐ विश्ववशङ्कर्यै नमः ॐ महारूपाये नमः ॐ महेश्वर्यै नमः ॐ महेन्द्रिताये नमः ॐ विश्वव्यापिन्यै नमः ॐ देव्यै नमः ॐ पशूनाम् अभयङ्कर्यै नमः ॐ कालिकाय नमः ॐ भयदाय नमः ॐ बलिमांसमहाप्रियाये नमः ॐ जयभैरव्ये नमः ॐ कृष्णाय नमः ॐ परमेश्वरवल्लभाये नमः ॐ सुधाय नमः ॐ स्तुत्यै नमः ॐ सुरेशान्यै नमः ॐ ब्रह्मादिवरदायिन्यै नमः ॐ स्वरूपिण्यै नमः ॐ सुराणाम् अभयप्रदायै नमः ॐ वराहदेहसम्भूताय नमः ॐ श्रोणीवारालसे नमः ॐ क्रोधिन्यै नमः ॐ नीलास्याय नमः ॐ शुभदायै नमः ॐ अशुभवारिण्यै नमः ॐ शत्रूणां वाक्स्तम्भनकारिण्यै नमः ॐ शत्रूणां गतिस्तम्भनकारिण्ये नमः ॐ शत्रूणां मतिस्तम्भनकारिण्ये नमः ॐ शत्रूणाम् अक्षिस्तम्भनकारिण्ये नमः ॐ शत्रूणां मुखस्तम्भिन्ये नमः ॐ शत्रूणां जिह्वास्तम्भिन्यै नमः ॐ शत्रूणां निग्रहकारिण्ये नमः ॐ शिष्टानुग्रहकारिण्यै नमः ॐ सर्वशत्रुक्षयङ्कर्ये नमः ॐ सर्वशत्रुसाधनकारिण्यै नमः ॐ सर्वशत्रुविद्वेषणकारिण्ये नमः ॐ भैरविप्रियायै नमः ॐ मन्त्रात्मिकायै नमः ॐ यन्त्ररूपायै नमः ॐ तन्त्ररूपिण्ये नमः ॐ पीठात्मिकायै नमः ॐ देवदेव्ये नमः ॐ श्रेयस्कर्ये नमः ॐ चिन्तितार्थप्रदायिन्ये नमः ॐ भक्तालक्ष्मीविनाशिन्ये नमः ॐ सम्पत्प्रदायाय नमः ॐ सौख्यकारिण्यै नमः ॐ बाहुवाराह्यै नमः ॐ स्वप्नवाराह्यै नमः ॐ भगवत्यै नमः ॐ ईश्वर्यै नमः ॐ सर्वाराध्यायै नमः ॐ सर्वमायायै नमः ॐ सर्वलोकात्मिकायै नमः ॐ महिषासनाय नमः ॐ बृहद्वाराह्यै नमः इति श्रीमहावाराह्य अष्टोत्तरशतनामावळिः ॐ श्रीमात्रे नमः